ଫ୍ରେଣ୍ଡସ୍, ସ୍ୱାଗତ କରୁଛି ଆଉ ଗୋଟେ ନୂଆ ଫ୍ରେଶ୍ ଭିଡ଼ିଓକୁ। ତ ଆଜି ହେଉଛି ଗଣେଶ ପୂଜା। ତ ଆମ ସାହିରେ ଗଣେଶ ପୂଜା କେମିତି ହେଉଛି, ଆପଣଙ୍କୁ ମୁଁ ଭିଡ଼ିଓଟି କରିକି ଦେଖେଇବି। ତ ଏବେ ଆମେ ଯାଉଛୁ, ଆମ ସାହିରେ କିଭଳି ଭାବରେ ଗଣେଶ ପୂଜା ହେବ ତାହାର ଫୁଲ୍ ଭିଡ଼ିଓ ମୁଁ ଆପଣମାନଙ୍କୁ ଦେଖେଇବି। तत्पश्चात् प्रजापतिः प्रव्याधमग्निः कहिणोमि दूरं गमनादत्सः प्रदाः। ॐ नमो अग्नये नमो गणपत्याग्नये नमः। गणपत्याग्नये नमः स्वाहा। गणपत्याग्नये जय गणेश जय गणेश जय गणेश देव। महाग्रहाय स्वाहा। नागराहवे स्वाहा। ସମସ୍ତ इंद्राय किंकेतवे स्वाहा। ग्रहपञ्चलोककालेभ्य स्वाहा। नम इंद्राय स्वाहा। अग्नये स्वाहा। रमाय। ଇଆଡ଼େ ମୁହଁଟା କରୁନ। ଆଇଲା। स्वाहा स्वाहा। नमः ओम गंगणपतये स्वाहाय विघ्नेश्वराय। ओम गंगणपतये स्वाहाय विघ्नेश्वराय नमः। रिधिदिव्यै स्वाहा रिधिदेव्यै सिद्धिदेव्यै स्वाहा सिद्धिदेव्यै मूषिकवाहनाय धर्मराजाय स्वाहा। नमो गणपतये सपरिवाराय त्र्यम्बकमहारुद्राय नमः शिवाय स्वाहा। अपर्णा पार्वतीदेव्यै स्वाहा। कुमार कार्तिकेयाय स्वाहा। ततः शिव सपरिवाराय स्वाहा। ओम आपदामपहर्तारं सतीथ्याय। ଆଳତି ଗଳ୍ପ ହଉ ନା ସନ୍ତକ ହଉ? ଆଳତି ଗଳ୍ପ ନଡ଼ିଆ କାଇଁ? ओम पुनस्तादित्या रुद्रावसनसुभेतां पर्वमहोपस्यैः नूतनत्वः वर्धयस्वः सत्या सन्तुः यजमानस्य पूर्णकामाः स्वाहा। इदं पूर्णायै। नमो यज्ञेन यज्ञमयजं तदेव अपसन्तु। नमो यज्ञेन यज्ञमयजं तदेव। तानि धर्माणि प्रथमं न्यासन्नः एहनाकः महिमानः सतन्द्र यत्र पूर्वे साध्य सन्ति देवाः स्वाहा। इदं पूर्णायै। नमो आपदामुपहतां दातां लोकाभिराम श्रीराम भूय भूय नमाम्यहं। राम रामाय नमः स्वाहा। बुद्धिभवसंहारकारिणि केशहारिणि सर्वस्वयं श्रीसीता मतहं रामबन्धं श्रीसीतायै स्वाहा। सपद हाँ ठीक। सपत्नीकाय लक्ष्मणाय स्वाहा। सपत्नीकाय भरताय स्वाहा। सपत्नीकाय शत्रुघ्नाय स्वाहा। नमो भगवते आञ्जनेयाय महाराय वेदात्मकाय स्वाहा। धन्यवाद। अहं ततः सपत्नीकाय अहं स्वाहा। लक्ष्मीनारायणाभ्यां स्वाहा। कुमारहेश्वराभ्यां स्वाहा। ब्रह्मा गायत्री सावित्री सरस्वतीभ्यः स्वाहा। महागायणाय स्वाहा। गणेश्वराय स्वाहा। गणेश्वराय स्वाहा। अहं ततः पीठेश्वरी सुलगुडी स्वाहा। इदं सुलगुडी दिव्यै धुमानु दिव्यै स्वाहा। इदं धुमानु दिव्यै। ଘଟି ଅଛି, ଘଣ୍ଟ ଦରକାର। ଘଣ୍ଟ। नमो गणराजेश्वरी नागाश्वरी दिव्यै स्वाहा। इदं नागाश्वरी दिव्यै बलराम दिव्यै स्वाहा। नमो बलराम दिव्यै स्वाहा। नमो रामचन्द्र दिव्यै स्वाहा। नमो तरातारिणी दिव्यै स्वाहा। नमो शंकरतारिणी दिव्यै स्वाहा। नमो गणपति पुरुषोत्तमाय स्वाहा। नमो गन्धधाराय स्वाहा। नमो दुर्गाय स्वाहा। ଝିଅ, ଏଇ ଏଇ। ଆଉ ହେଇଠି କାହିଁ ଠିଆ ହେଲେ? ଭିତରେ ଠିଆ ହେଲେ କଣ ଇଏ ହେଇଯିବ? ଡାକିଦେ। ପାଟିରୁ ବାହାରୁନି। ହେଲା। ଆରେ। ଗୁନୁନ ଝୁରେ ହେଲା, ଏଇ ଛୁଞ୍ଚା ଦେଲେ ନା କେତେ ଭଲ ଘରେ କେତେ ଭିଡିଓ କରି ଆଉଛି ବାହାରେ। ଏପଟେ ସରିଯାଉ ତ, ମୁଁ ଏଠି ପଳେଇ ଆସିବି। ସରୁ ବ୍ୟସ୍ତ ଇଏ କରି ଦେଇଦେବ। କୁଣ୍ଡ ଉଦରାୟ ଚନ୍ଦନ ବିଦମ ସ୍ୱାହା। ପୁଷ୍ପାଞ୍ଜଳି ସରୁ, ଝଡ଼ା ସରୁ। କେତେ ଅଛି ଆହୁରି ଆଗକୁ ଦେଖ। ଆରତି ଏଥିରେ କରିଦବା। ହଁ, କର। ଆଣିଲା ବେଳକୁ ଏଟା ରାତି ପାଇଯାଇଥିବ। ଆଉ ଗୋଲମରିଚଟା କୋଉଥିରେ ପକେଇବେ? କଣ? ନିଅନ୍ତୁ ଏଇଟା। ଏଲେ ପକ୍ଷୀ ପୁଷ୍ପ ଏପଟେ ସରୁ, ତାପରେ। ଯେ ଆସେ। ଗୋଟେ ଥର କର। ଏଇ କୋଣରେ ଠିଆ ହେବା ପାଇଁ। ନାଇଁ, ଏଇଟା ହେଲେ ଭଲ। ଲୋକଙ୍କର ଆସିବା। ଏଇଟା ଦିଅ। ଲୋକଙ୍କ ଆସିଲେ ଭଲ। ପକେଇ ଦଉନ। ଭାଗ୍ୟସଦ୍ୟା ସୁମନସା ସର୍ବକାମେ जनयत्वां नमामि गजाननम्। ॐ विघ्नेश्वराय वरदाय सुरप्रियाय लम्बोदराय सकलाय जगोद्धिताय विभूषिताय गौरीसुताय गणनाथ नमो नमस्ते। ॐ विघ्नेश्वर विघ्नधन्तनिवारणैकतरणी विघ्नाटवी हव्यवाह विघ्नो व्यालकुलाभिमान गरुडो विघ्ने भवञ्चानन विघ्नो तुङ्गगिरि प्रभेदन पवि विघ्नाम्बुधे बाडवो विघ्नाम्भौ गगनः प्रचण्ड पवनो विघ्नेश्वरो पातु वः। नमो विघ्नेश्वराय नमः। पराधानि सहस्राणि क्रियन्ते अभिनिश्मया दासोय प्रतिमा दत्यो क्षमसो परमेश्वर तव अभयपादपद्मे भक्तिमन्त्रपुष्प निवेदयामि। प्रार्थना पूर्वको नमस्करोमि। ईश्वर कल्याण करुण महाप्रभु बोला तत्र गच्छ हुतासनः समुद्र गच्छ स्वाहा अंतरिक्ष गच्छ स्वाहा କଣ? ନାଇଁ, ଆଉ ନାଇଁ ହେଲା। ଅଛି। ब्रह्म भोजनानि प्रजापति देवतं देव ब्राह्मणेभ्यो गात्रमहं उत्सर्जते अग्नि प्रतिष्ठा देव सर्वन्ये प्रतिष्ठितः तस्मै धनं प्राणेन प्रियतां जनार्दन आयु आरोग्य प्राप्तिरस्तु। पश्यन्तु। श्री शुभमस्तु, श्री शुभमस्तु, श्री शुभमस्तु। यथोर्भव शुचिर्भव इष्टसीमान भव ब्रह्म आयुर्भव पूर्णमांसे फलप्राप्तिरस्तु। सर्वमग्रः समीकृपणम् एकधा फलदा भवतु। सूर्यं सौरमथे ध्रुवं षण्मङ्गलो मङ्गलं सद्बुद्धिः सौधौ गुरुश्च गुरुतां शुभं सुखं सन्धनि राहु बाहुबलं करोतु सततं केतु कुलस्य उन्नति नित्यप्रतिकरा भवतु मम। ତ ସାଙ୍ଗମାନେ, ମୁଁ ଆପଣମାନଙ୍କୁ ସକାଳେ ଦେଖେଇଥିଲି ଆମ ସାହିରେ କେମିତି ଭାବରେ ପୂଜା ହେଉଥିଲା। ମୁଁ ଏବେ ଆପଣମାନଙ୍କୁ ଦେଖେଇବି କି ଆମ ଦଶପଲ୍ଲାରେ କେଉଁଠି କେଉଁଠି ପୂଜା ହୋଇଛି ଏବଂ ବିଭିନ୍ନ ପ୍ରକାର ମେଢ଼କୁ ଦେଖେଇବି। ଆଜି ତ ବର୍ଷା ହେଉଛି, ଦେଖିବା ଯଦି ସମ୍ଭବ ହେଲେ ଦେଖେଇଦେବି। ତଥାପି ଚେଷ୍ଟା କରିବି ଆଜି ଭିଡ଼ିଓ କରିକି ଆପଣମାନଙ୍କୁ ଛାଡ଼ିବା ପାଇଁ। ତ ଏବେ ତ ସନ୍ଧ୍ୟା ହେଇଗଲାଣି, ଦେଖିବା ରାତିରେ ମୁଁ ଆପଣମାନଙ୍କୁ ଭିଡ଼ିଓ ବାହାର କରିକି ଦେଖେଇବି। हा सुख करता, दुःख हरता, वार्ता विघ्नाची. पूर्वी प्रेम कृपा जयाची, सर्वांगी सुंदर शेंदुराची, कंठी सलके माल मुक्ता फळाची। जय देव जय देव। तेरा ही नाम पुकारूं मैं, साथ तेरा बस जाऊं मैं। तू आदि अंत महिमा तेरी हम पर बरसाए रखना, मेरी बिगड़ी बनाना। जय देव जय देव जय देव जय देव जय देव जय देव जय मंगल मूर्ति, दर्शन मात्रे मन कामना पूर्ती। जय देव जय देव। देवा हो देवा गणेशा लंबोदर गणेशा, ओम गं गणपते नमः। ओ देवा हो देवा गणेशा लंबोदर गणेशा, ओम गं गणपते नमः। सुख करता दुःख हरता वार्ता विघ्नाची, पूर्वी पूर्वी प्रेम कृपा जयाची, सर्वांगी सुंदर शेंदुराची, कंठी सलके माल मुक्ता फळाची। जय देव जय देव। तेरा ही नाम पुकारूं मैं, साथ तेरा बस जाऊं मैं। तू आदि अंत महिमा तेरी हम पर बरसाए रखना, मेरी बिगड़ी बनाना। जय देव जय देव जय देव जय देव जय देव जय देव जय मंगल मूर्ति, दर्शन मात्रे मन कामना पूर्ती। जय देव जय देव। देवा हो देवा गणेशा लंबोदर गणेशा, ओम गं गणपते नमः। ओ देवा हो देवा गणेशा लंबोदर गणेशा, ओम गं गणपते नमः। सुख करता दुःख हरता वार्ता विघ्नाची, पूर्वी पूर्वी प्रेम कृपा जयाची, सर्वांगी सुंदर शेंदुराची, कंठी सलके।